जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। द्वितीयः श्लोकः। सन्न्यासः कर्मयोगश्च निःश्रेयसकरा उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ओम। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् कर्मसन्न्यासयोगं शिक्षयति। परमात्मा वदति, अर्जुन, ज्ञानयोगं करोषि चेत् मोक्षं प्राप्स्यसि। कर्मयोगाभ्यासमपि मोक्षं दास्यति। तथापि एतयोः कर्मयोगः एव श्रेष्ठः। किमर्थं श्रेष्ठतमं? कर्मानुष्ठानं तव स्वभावः प्रकृतिः च। स्वकर्म कर्तुं तव स्वभावं न परिवर्तनीयम्। किं करोषि तथा कथं कर्तव्यम् इति ज्ञात्वा यदि त्वं स्वकर्माणि करोषि तानि कार्याणि कर्मयोगं भवन्ति। कर्मयोगः एव उत्तमं तथा मोक्षं प्राप्तुं श्रेष्ठतममार्गः अस्ति अर्जुन। एवं भगवान् श्रीकृष्णः कर्मयोगं कर्तुम् अस्मान् सर्वान् प्रोत्साहयति। परमात्मनः उपदेशान् ध्यायन्तः वयं सर्वे कर्मफलमनिच्छन् अस्माकं नित्यकर्माणि, नैमित्तिककर्माणि, काम्यकर्माणि च कुर्मः। अहम् एतत् करोमि इति भावं निवर्तयामः। अपि च एतत् मम कृते अस्ति इत्यपि न चिन्तनीयम्। भगवान् एव मम माध्यमेन सर्वाणि कर्माणि करोति तथा कर्मफलानि अपि भगवतः एव इति वयं मन्यामहे। एतत् कर्म भगवतः अस्ति इति विचिन्त्य वयं स्वकार्याणि कुर्मः। एतया मनोभावनया वयम् अस्माकं दैनन्दिकजीवने कर्मयोगं कुर्मः तथा परमात्मनः वचनानि अनुसरामः। सन्न्यासः कर्मयोगश्च निःश्रेयसकरा उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु।
एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। सन्न्यासः कर्मयोगश्च निःश्रेयसकरा वुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ॐ सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। श्रीमन्नारायण, करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण।